नमाम्यञ्जनीनन्दनं वायुपुत्रं नमामि प्रभुं वानराणां गणानां सदा रामनामामृतं सेवमानं नमामि प्रभुं मारुतिं रामदूतं तडिततेजसं वायुवेगं बलिष्ठं चिरंजीविनं दिव्यवजांगदेहं दितेः संततिं संहरन्तं कपिन्द्रं वरेण्यं शरण्यं नितान्तं भजेहं महासागरं लीलया लंघयित्वा त्वयाश्वासिता भूमिकन्या सशोका त्वया राक्षसेन्द्रस्य लंका विदग्धा त्वयैतादृशी स्वामी सेवा विधत्ता त्वदीयेन वेगेन तुल्यो न वायुर्न वा मानसं मानवानां कपीश सुमित्रा सुत प्राणरक्षार्थमेव गिरीन्द्राग्रमुत्पाट्य वेगेन नीतम् वरिष्ठा वदान्यास्ति सेवा त्वदीया प्रभुरामचन्द्रस्त्वयैव प्रसन्नः त्वमेवासि चादर्शभूतो नराणां भवत्पादपद्मं सदा वन्दनीयम् त्वमेवाग्रणी धीर्वराणां नराणां त्वमेवासि नेता बलोपासकानां भुभुकारणादेन रक्षः समूहास् त्वया नाशिता वानरेन्द्रेण सर्वे दशास्यस्य कीर्ति विनाशं नयन्तं सुदीनां जनांस्तारयन्तं कपिन्द्रं प्रभो रामचन्द्रस्य भक्तानवन्तं हनुमन्तमेकं स्मरामि प्रभाते अहंकारयुक्तश्च विद्यामदांध सदा द्रव्यलुब्धो अहं क्रोधहीनः महामोहयुक्ते भवेस्मिन् निमग्नं हनुमन् हताशं जनं पाहि नित्यम् इमं संस्तवं रामदूतस्य रम्यं पठेत् सादरं यो नरो भक्तियुक्तः समस्तानि दुःखानि नीत्वा विनाशं भवेतस्य वातात्मजः सौख्यदाता।